గారి హృదయమైన, మా నిట్టల కిరణ్మయ్య గారి హృదయమైన, లేదు మా రమాదేవి గారి హృదయమైన, మారుతి ఇందిర గారి హృదయమైన, ప్రేమలత గారి హృదయమైన, అనంతలక్ష్మమ్మ గారి హృదయమైన లోపలికి తెరిచి చూస్తే మనందరినీ కలపడానికి మూల కారణం ఆ వెనకాల కనిపిస్తున్నారే జగద్గురువులు, శృంగగిరి సార్వభౌములు, అనంత శ్రీ విభూషితులు శ్రీ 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 భారతీ తీర్థ మహాస్వామి చరణులు, శ్రీ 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 విధుశేఖర భారతి మహాస్వామి చరణులు. మీ అందరి హృదయంలో కూడా వారి వల్ల మాత్రమే ఈ కలయిక మనందరికీ అవటం సాధ్యమైంది తప్ప గురువు అనుగ్రహం లేందే ఈ ప్రపంచంలో ఏది సాధించలేం. ఏది నిజమైనటువంటి పీఠమో, ఎక్కడ ఇంత ఘోర కలిలో కూడా నిజమైన సనాతన ధర్మాన్ని మనం చూడగలమో అలాంటి ధర్మపీఠాన్ని ఆశ్రయించి మనం అందరం కూడా ఉన్నాం. ఒక్కసారి మా గురువుగారు మొన్న రాత్రి పెద్దలు పరమపదించటం అయింది. వారు ఖచ్చితంగా కైలాసంలో పరమేశ్వరుడి సన్నిధానంలో ఉంటారు. వారి జీవితం అంతా అంతే గొప్పగా గడిపారు, వైదికంగా గడిపారు. మీ అందరికీ తెలిసే ఉంటుంది, బ్రహ్మశ్రీ ముదిగొండ శంకర శర్మ గురువుగారు. వారు చాలా అసలు పూర్తిగా శృంగగిరి జగద్గురువులు, పీఠము, వేదము, ధర్మశాస్త్రాలు ఇదే జీవితం తప్ప ఇంకొక జీవితంగా కూడా లేకుండా ఉన్నారు. మనమందరం ఒక్కసారి మనస్ఫూర్తిగా వారిని ఒక్కసారి తలుచుకొని ఆ కైలాసంలో పరమేశ్వరుడి పదపద్మాల చెంత వారు అలా కూర్చొని ఉండాలని ప్రార్థిద్దాం. ఆయనని అలా పరమేశ్వరుడు అనుగ్రహించి కూడా ఉంటాడు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహంత్వా సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః అని చెప్పి ఇక సౌందర్యలహరిని ఆరంభం చేసుకుందాం. అమ్మ, ఎప్పుడు ప్రతిసారి నేను చెప్పేటటువంటి మాట, మనందరం కూడా శృంగేరికి వెళ్ళినప్పుడు భారతీ తీర్థస్వామి వారు అప్పుడు కొద్దిగా మాట్లాడేవారు. ఇప్పుడు పూర్తిగా మాట్లాడడం మానేశారు. వారు మాట్లాడడం మానేశారంటే మనలాగా ఆలోచించకండి, ఆయన పూర్తి ధ్యానంలోకి వెళ్ళిపోయారని అర్థం. అర్థమైందా? మాట్లాడడం మానేశారంటే మనం ఏం చేస్తాం మేడం అని అడగండి వెంట నేను. అర్థమైందా? వారు ఇంక మన స్పృహలో ఉండరనమాట, ధ్యానంలో ఉంటారు ఎప్పుడూను. వారిని ఏం ఆశీర్వదించమంటారు, ఇంతమందిని తీసుకొచ్చారు అని అడిగారు ఆయన ఆ రోజున. వారు అడిగినప్పుడు సౌందర్యలహరి విస్తృత ప్రచారం అవ్వాలి, అందరిలోనూ ఐకమత్యత ఉండాలి అని అడిగాను నేను. ఎందుకంటే ఆడవాళ్ళకి ఐకమత్యత లేదు, ఇద్దరుంటేనే గొడవలని ఒక మాట అంటూ ఉంటారు ఎప్పుడూను. మన గురువుగారు అంటూ ఉంటారు, ఎలా భరిస్తున్నారు ఇంతమందిని, మనంత యూనిటీగా ఎవరుంటారు చెప్పండి. ఎలక్షన్ అయినా ఊరెళ్ళినా అయినా ఇంతమంది వచ్చారు. అలా కాదు, యూనిటీ లేదంటే తప్పట్లు కొట్టేస్తే వినపడదని మాట్లాడే మాట. నేను మొగుడిని కొడితే అసలు రేపటి నుంచి ఉంటామా మేము బతికి? అందరూ కూడా మహాపతివ్రతలు కనుకనే వాళ్ళ సౌందర్యలహరి పారాయణ చేయగలుగుతున్నారమ్మా. మామూలు పతివ్రతలు కాదు మీరు అందరూను. ఆయన అలా అంటారు ఏదో ఒకటి మన్ని, కానీ ఇక మొదలు పెడదాం. వందే గజేంద్రవదనం వామాంకారూఢవల్లభాశ్లిష్టం కుంకుమ పరాగశోణం కువలయ నిజారకోరకాపీడం సౌందర్యలహరీ కర్త్రే సర్వమంగళదాయినే శంకరాచార్యవర్యాయ యతిరాజాయ తే నమః. శివస్యేచ్ఛాయుక్తో యది భవతి శక్త ప్రభవితుం న చేదేవం దేవో న ఖలు కుశలః స్పందితుమపి అతస్త్వామారాజ్యాం హరిహర విరించాదిభిరపి ప్రణంతుం స్తోతుం వా కథమకృత పుణ్య ప్రభవతి తనీయాన్ సంభాసుం తవ చరణ పంకేరుహభవం విరించిం సంచిన్వన్ విరచయతి లోకాన వికలం వహత్యేనం శౌరిః కథమపి సహస్రేణ శిరసాం హరసంశుద్ధేనం భజతి భసితో ధూళన విధిం అవిద్యానామంతస్తిమిరమిహిర ద్వీపనగరీ జడానాం చైతన్య स्तबकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्म जलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः स्वमेका नैवासि प्रकटितवराभीत्यभिनय भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्या प्रणत जन सौभाग्य जननी पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेख्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुपौष्पं मौली मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायोदनरदः। तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीधाम हरिकलभकुम्भस्तनलता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना। धनुर्बाणाभासं शृणिमपि दधाना करतलै पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका। सुधा सिन्धो मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो वनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिव पर्यङ्क निलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। मयि मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसि। सुधाधारा सारै शरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्या स्वां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणीं। चतुर्भिः श्रीकण्ठे शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः। चतुश्चत्वारिंशत् वसुदलकलास्रत्रिवलया त्र्येकाभिः सार्धं तव शरणकोणा परिणता। त्वदीयं सौन्दर्यं तुगिलगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकौ सुख्या अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीं। नरं वशीयांसं नयन विरसं नर्म सुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः। गलद्वेणीबन्धा कुचकलशविस्रस्तसिचया हठादृज्जकाच्यो विगलिततुकूला युवतयः चितौ 56 द्विसमधिकपञ्चाशदुदके हुताशे वा 60 चतुरधिकपञ्चाशदनिले दिवि 32 मनसि च 64 मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रा सत्राणा स्फटिकघटिका पुस्तककरां सगृह्णत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरा द्राक्षा मधुरि मधुरेणा फणितयः कवीन्द्राणां चेता कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्य तरुणकर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममि सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामुर्वी अरुणिमनिमग्ना स्मरति यः भवन्तस्य तस्य वनहरिणशालीननयना सहोर्वश्यावश्या कति कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदधो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकलां ससज्ज संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमाप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्ती मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव जरपृष्ठान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वी तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदिकमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरी भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र सुरमुदरीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के वृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता। हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेत स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन् मुकुलितकरोतं समकुटा विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्त्री माहेन्द्री विततिरपि संमीलितदृशा महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्य क्रमणमसनादाहुतिविधिः प्रणाम संवेश सुखमखिलमात्मात्मनदृशा सपर्या पर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विभज्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यश्रेणं कबलितवत कालकलना न शम्भोस्तन्मूलं तव जननि काटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोके विजयते स्वदेहोद्भूताभिरुणिभिरणिमाचाभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्ने विरजयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थिरसत्तसिद्धि प्रससभरतन्त्रैः पशुपतिः पुनस्तन्निर्बन्धा अखिलपुरुषादैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमपातीकरतिदम् शिवशक्ति कामः क्षितिरधरविस्सीतकिरणः स्मरोऽहं सचक्रः तदनु च परामारवरयः अमीहृल्लेखाभि त्रिषुभिरवसानेषु घटिता भजन्ते वर्णासे तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरभिकृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी जयमुभयसा। पदयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सालतिरसि त्वमापस्त्वं भूमि त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन विभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराज्यां भक्त्या रमिशसि शुचीनामविषये निरालोके लोके निवसति हिमालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवी अभिशिवसमानव्यवसितां ययोगाध्यायान्त्या शशिकिरणसारूप्यसरणे विधूतान्तर्भान्ता विलसति चकोरीव जगति समुन्मीलसंवित्कमलमकरन्दैकरसिकं वदेहं सद्भङ्गं किमपि महतां मानसचरम् यदालापादष्टा दशगुणितविद्यापरिणतिः यदा दत्ते दोषा गुणमखिलमध्यापयैव तव स्वादिष्टाने भूतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीतां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणतेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जग्ने जनक जननी मज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सरीरे यच्छाया चूर्णशबलं चन्द्रशकलं धनुषौनासीरं हिमिथिलमिभग्नाति धिषणां तुलोतु द्वान्तं न तुलितदलितेन्दीवरवनं घनस्निग्धश्रेष्ठं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमधनवाटी विटपिनां तनोतु क्षेमं न तव मदन सौन्दर्यलहरी परिवाह स्रोत सरणिरिव श्रीमन्त सरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा दिशां वृन्दैवन्दी कृतमिव नवीनार्ककिरणम् अराळै स्वाभाव्या हरिकलभसश्रीभिरलकै परीतं ते वक्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन्। ललाटं लावण्य द्युतिविमलमाभाति कवय द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्या सन्न्यासा उभयमपि सम्भूय च मिथः सुधालेपज्योतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि तदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्ये तरक गृहीतं रतिपते प्रकोष्ठे मुष्टौ च सकयति निगूढान्तरमुमे अहं सूते सव्यं तव नयनमर्कात्मकतया प्रिया मां वामन्ते सृजति रजनी नायकतया तृतीया ते दृष्टि दरगलित हेमाम्बुजरुचिः समादत्ते सन्ध्या दिवस निशयोरन्तरचरिं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयै कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ति दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरणौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्र तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हरायिभ्यो गीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि ददति पुराम्बे तु चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्रा धनरति कुलोत्तं सकलिके तवाकर्णा कृष्णा स्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति कन्नेत्र हृदयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजसत्त्वं बिभ्रमयिति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैनेत्रै अरुणधवलश्यामरुचिभिः गलश्रोणो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् निवेशोन्मेषाभ्यां प्रलयमुदयं याति जगति तमेचाहु सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिभृतनिमेषास्तव दृशः तवापर्णे कर्णे जगनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा शबरिकाः इयं च श्रीभद्र चतपुटकवाटं। क्षपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिर्यथा वने वा हर्म्ये वा समकर निपातो हिमकरः। अरालं ते पाणि युगलमकराजन्यगणये नगेशामाधत्ते कुसुमशरकोदण्डकुतुकम्। तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्दानधिषणाम्। स्फुरद्घण्टाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मगदनम्। यमारुह्य गृह्य तव निनतमर्केन्दुचरणम् महावीरो मार प्रमदपतये सज्जितवते। सरस्वत्या सूक्ति अमृतलहरी कौशलहरी पिबन्त्या सर्वाणि श्रवणचुरुकाभ्यामविरलम्। चमत्कारश्लाघा चलितशिरस कुण्डलगणो झणत्कारैस्तारै प्रतिवचनमाचष्टैव ते। असौ नासावंशा तुहिनगिरिवंशध्वजपटी करीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्यायतासां बहिरपि च मुक्ता मणिधरः। प्रकृत्या रक्ताया तव सुदतिदन्तश्च दरुचे प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता। न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं तुलामज्जारोढुं कदमिव विलज्जेत कलया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासि अतिरसतया चञ्चुजडिमा। अतस्ते शीतांशो अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जितधिया। अविश्रान्तं सत्यो गुणगणकथाम्रेण जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदाग्रासीनाय स्फटिकदृशदाच विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्य अपहृतशिरस्त्रैकवचिभिः निवृत्तैश्चण्डाश त्रिपुरहर निर्माल्य विमुखैः। विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकला विलीयन्ते मातः तव वदनताम्बूलकबला। विपञ्चा गायन्ति विविधमपदानं पशुपते त्वया रब्धे वक्तुं चलितशिरसा साधुवचने। तदीयैर्माधुर्यै अपलपिततन्त्रीकलरवां निजां वीणावाणी निचुलयति चोळेन निभृतं। कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया। करग्राह्यं शम्भो मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूमः तव चुबुकमौपम्बरहितम्। भुजाश्लेषा नित्यं पुरगमयितु दण्डकवती तव ग्रीवा धत्ते मुखकमलनाल श्रियमियं सतश्वेता काला गर्भहुल जम्बालमलिना मृणालीलालिज्यं वहति यतदोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानत प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमानैव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्तौति वदनैः नगेभ्यः प्रथममदनादन्धकरिपो चतुर्णां शीर्षाणां समभयहस्तार्पणधिया नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुने कयाचिद्वा साम्यं भजतु कलया हस्तकमलं यदि क्रीडलक्ष्मी चरणललाचारसचनं समं देवी सन्द विभवदनपीतं सर्वयुगं तदेदं न खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्या शङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिति अमूते वक्षोज अमृतरसमाणिक्यकुतुपो न सन्देहस्छन्दो न भवति पताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावज्यापि विरतवदनाक्रौञ्चदलनौ वहत्यम्बस्तम्भे प्रकृतिभिः तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः वयपारावारः परिवहति सारस्वतमिव दयावद्या दत्तं द्रविडशिशुरास्माद्गतवयत् कवीनां प्रौढानाम् अजनिकमनीय कवयिता हर क्रोधज्वाला बलिभिरबलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जना समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोऽनन्तरगतं तनौ भूतं व्योम प्रविशति वनाभिं कुहरिणीं स्थिरो गङ्गावर्ता सनमुकुलरोमावलिलता करावालं कुण्डं कुसुमशरतेजोहुतभुजग रते लीलागारं किमपि तव नाभिर्गगनगतं। सिद्धिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते। निसर्गक्षीणस्य स्थलतटभरेण क्रमजुषो नमन्मूर्ते नारी तिलकशनकैः इव। चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्ते नो भवतु कुशलं शैलतनये। कुचौ सज्जसिद्ध्यन्तटघटितकूर्पासविदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता। तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधानदं देवी त्रिवलवली वल्लिभिरिव। गुरुत्वं विस्तारं क्षितिरपति पार्वती निजा नितम्बादाच्छिद्य त्वयि हरणरूपेण निधने। अतस्ते विस्तूर्णो गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च। करीन्द्राणां शृङ्गां कनककदलीकाण्डपटलीं उभाभ्यामोरोभ्याम् उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्यो प्रणतिकठिनाभ्यां गिरिसुते निधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गे ते विषमभिषिको बाणमकृता। यदग्रे दृश्यन्ते दशशरफलापादयुगली न चागच्छद्मानव सुरमकुटशानैकनिशिता। श्रुतीनामूर्धानो ददति तव यौ शेखरतया ममापेतौ माधव शिरसि दयया देहि शरणौ। ययोपाद्यं पादः पशुपतिजटाजूटतटिनी ययो राजा लक्ष्मी अरुणहरिचूडामणिरुचिः। नमो वाकं भ्रूमौ नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते। असूयचतन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्गेलितरवे। वृषा कृत्वा गोत्र स्खलनमदवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते। चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणै किलिकिलितमीशानरिपुना। हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणा निशिचरमभागे च विशदौ। वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम्। पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतः सद्भिः कठिनकमठीकर्परतुलां। कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदा दायान्यस्तं दृशति दयमानेन मनसा। न कैनाकस्त्रीणां करकमल संकोच शशिभिः तरुणां दिव्यानां हसत इव ते चण्डि चरणौ फलानि स्वस्तेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमग्नाय ददतो ददाने दीनेभ्यः श्रियमनिशमासानुसदृशीम् आनन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार सबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणशरणतां पदन्यास क्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसाल जगति अरस्तेषां शिक्षां सुभगमणिमञ्जीररणिता चलाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अराळाकेशेषु प्रकृतिशरणामन्दहसिते शिरीषाभाजिते दृषदुफलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरसिजारोहविषये जगत्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्क कस्तूरी रजनिकरबिम्बं जलमयं कलाभिकर्पूरै वरकतकरण्डं निपीडितम् अतस्तद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधि भूयो भूयो निपीडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयो सपर्या मर्यादा तरलकरणानामसुलभा तदा ये ते नीता शतमकमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिरणिमाजाभिरमरा कलत्रं वैरात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरव्यसुलभः गिरामावुर्देवी द्रुहिण गृहिणी मागमविदो हरे पद्मे पद्मा हरससरे मध्यतनया तुरीया कापि त्वं तुरधिगमनिस्सीम महिमा महामाया भीषं भ्रमयसि परब्रह्म महिषी कदा काले मातः कदय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा तत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव शपितपशुपा। रसयति रसं तद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूते चन्द्रोपगदलवैरव्यरचना स्वकीयैरम्भोभिः सलिलमिति सौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम्. మా అందరు కాలభైరవాష్టకం తీయండి, కిరణ్మయి చదువుతారు. దేవరాజ సేవ్యమాన పావనాగ్రి పంకజం వ్యాళయజ్ఞసూత్రమిందుశేఖరం కృపాకరం నారదాదియోగి బృందవందితం దిగంబరం కాశికాపురాధినాథ. భానుకోటి భాస్వరం భవాబ్ది తారకం పరం నీలకంఠమీప్సితార్ధదాయకం త్రిలోచనం కాలకాలమాంబుజాక్షమాక్షశూలమక్షరం భైరవం భజే. శూలటం కపాసదండపాణిమాదికారణం శ్యామకాయమాదిదేవమక్షరం నిరామయం భీమ విక్రమం ప్రభుం విచిత్రతాండవ ప్రియం భుక్తిముక్తిదాయకం ప్రశస్తచారు విగ్రహం భక్తవత్సలం స్థితం సమస్తలోక విగ్రహం నిక్వణన్ మనోజ్ఞ హేమ కింకిణీలసత్క కాశికాపురాధినాథకాలభైరవం భజే. ధర్మసేతుపాలకం త్వధర్మ మార్గనాశకం కర్మపాశమోచకం సుశర్మదాయకం విభుం స్వర్ణవర్ణకేశపాశశోభితాంగమండలం కాశికాపురాధినాథకాలభైరవం భజే. రత్నపాదుకా ప్రభాభిరామపాదయుగ్మకం నిత్యమద్వితీయమిష్టదైవతం నిరంజనం మృత్యుదర్పనాశనం కరాళదంశ్రభీషణం కాశికాపురాధినాథకాలభైరవం భజే. అట్టహాస భిన్న పద్మజాండకోశ సంతతిం దృష్టిపాత నష్ట పాపజాలమోగ్రనాశనం అష్టసిద్ధిదాయకం కాశికాపురాధినాథకాలభైరవం భజే. భూతసంఘనాయకం విశాలకీర్తిదాయకం కాశీవాసి లోక పుణ్య పాపశోధనం విభుం నీతి మార్గ కోవిదుం పురాతనం జగత్రయం కాశికాపురాధినాథకాలభైరవం భజే. కాలభైరవాష్టకం పఠంతి యే మనోహరం జ్ఞానముక్తి సాధనం విచిత్ర పుణ్యవర్ధనం. శోకమోహదైన్యలోభకోపతాపనాశనం తే ప్రయాంతి కాలభైరవాగ్రి సన్నిధం ధ్రువం. అమ్మ అందరూ చక్కగా సౌందర్యలహరి పారాయణ చేశారు, చాలా సంతోషం. ప్రతి సంవత్సరం ఒక రోజు మనకి పసర్లపాటి బంగారయ్య శర్మ గారు గురువుగారు మనకు ఒక రోజు ఈ అవకాశాన్ని కల్పించి చక్కగా మనందరి చేత కూడా ఈ పారాయణ చేయిస్తున్నారు. ఇలా ఎప్పటికీ మనం కొనసాగి చేయాలని కోరుకుంటున్నాను అందరినీ. అలాగే ఈ అవకాశం ఇచ్చినటువంటి వారికి కూడా ధన్యవాదాలు. గట్టిగా ఒకసారి అందరూ, అదేంటమ్మా గట్టిగా కొడితే పైన టెంట్ ఊగాలి కదమ్మా గాలికి, గట్టిగా చక్కగా అనేక మందికి నేర్పించినటువంటి గురువు గారు వాళ్ళ ఇంట్లో వాళ్ళు కూర్చొని స్తోత్రం చదువుకుంటే వాళ్ళ ఇంటికే పరిమితం అయ్యేది. కానీ అమ్మవారు బహుముఖాలుగా ఆవిడ్ని వ్యాప్తి చేసుకోవాలి తత్వాన్ని అని ఆలోచించి శంకరుల దగ్గర ఎప్పుడో కైలాసంలో లభించి అక్కడి నుంచి తెచ్చి మొత్తం మనకు అందించిన తర్వాత ఆ తల్లి మళ్ళీ ఒక అంశభూతంగా ఈ పైన ఉండేటటువంటి పెద్దల అందరి హృదయాల్లోకి చేరి విస్తృతంగా ఇలా వ్యాప్తి చెందింది. విస్తృతంగా ఇది ఎక్కడికి వ్యాప్తి చెందుతోంది అంటే ఇవాళ ఈ పైనున్న వాళ్ళకి వాళ్ళ దగ్గర సౌందర్యలహరి నేర్చుకున్న వాళ్ళు ఎంతమందో వాళ్ళకే తెలియదు. వాళ్ళకి తెలియదు, మాకు లెక్క తెలుసు అని పొరపాటున వాళ్ళు అనుకున్నా వాళ్ళకి లెక్క తెలిసే అవకాశమే లేదు. కారణం, నేను మొన్న మధ్య వైజాగ్ వెళ్ళాను. అమ్మ చాలా బాగా పాడుతున్నారు సౌందర్యలహరి అంటే మేము ఈ పైన ఉన్న వాళ్ళే, ఒక్కళ్ళ పేరు కూడా నేను చెప్పను, ఫలానా వాళ్ళ బృందంలో నేను నేర్చుకుంటున్నాను, మీకు వాళ్ళు తెలుసా? లేదండి, యూట్యూబ్ పెట్టుకొని యూట్యూబ్లో వాళ్ళు ఎలా చెప్తున్నారో అలాగే మేము నేర్చుకున్నాక నేను ఒక 20 మందికి నేర్పించానండి అంది ఆవిడ. అంటే ఎన్ని శాఖోపశాఖలుగా ఇది విస్తరించి ఒక్క మన తెలుగు రాష్ట్రాలు కాదమ్మా, ఈ పైన కూర్చున్నటువంటి వాళ్ళు Australia, America, Thailand, Nigeria, USA, Canada, UK, Singapore, Germany, Dubai, United Arab Emirates, అలా ఎక్కడ ఎన్ని దేశాలు తీసుకుంటే అన్ని దేశాల్లో కూడా చాలామంది పెద్ద పెద్ద పదవుల్లో ఉన్నవాళ్ళు, పెద్ద పెద్ద స్థాయిలో ఉన్నవాళ్ళు, ఫలానా వేదిక మీద ఉన్న వాళ్ళ గురువులు మా గురువులండి వాళ్ళు అని చెప్పినటువంటివి విన్న ఉన్నాయి. నేను గట్టిగా ఏం మేం వినలేదు మీరే విన్నారా అని మీరు అడగచ్చు. కారణం, ఆదిశంకరాచార్య భక్త సమాజంలోకి వచ్చి కదా వారు పాడుతోంది, తత్వంలో కదా, మా పరిచయాలు బయట ఉంటాయి కదా, వాళ్ళు ఫోన్లు చేస్తారు కదా, ఆ ఫోన్ల ద్వారా వీళ్ళ యొక్క వ్యాప్తి విని నేను ఆశ్చర్యపోతూ ఉంటాను. మనమందరం అనుకుంటాం, అబ్బో చాగంటి వారికి చాలా పేరండి, అలాగే గరికపాటి వారికి చాలా పేరండి, సాంవేదం షణ్ముఖ శర్మ గారికి చాలా పేరండి, అదేవిధంగా వద్దిపర్తి పద్మాకర్ గారికి అదే స్థాయిలో ఈ వేదిక మీద ఉన్న ఏ ఒక్కళ్ళు తక్కువ లేకుండా అంత స్థాయిలో ప్రపంచవ్యాప్తంగా వ్యాప్తి చెంది స్తోత్ర రూపంలో ఈ ధర్మాన్ని ప్రచారం చేస్తున్నటువంటి పెద్దలు వీళ్ళందరూ. గట్టిగా ఒక్క స్తోత్రముతోటి ఆరంభం చేసింది అక్కడికి ఆగట్ల. స్తోత్రాల యొక్క రుచి ఎంత గొప్పగా ఉంటుందయ్యా అంటే, ముందు ఆరంభం ఏదో కాస్త సౌందర్యలహరి అని మొదలుపెట్టారు, అయిపోతుంది కదా నేర్చుకుంటే, మళ్ళీ ఇంకో కొత్త స్తోత్రం చెప్పాల్సిందే. ఒక స్తోత్రం నేర్చుకోవటం వచ్చిన వాళ్ళు ఇంకో స్తోత్రం నేర్చుకోవాల్సిందే. వెంటనే శివానంద లహరి అది అయిపోయిందండి. తర్వాత నేను అనుకోవటం కనకదుర్గానంద లహరి మిగిలిన్నట్టుంది. అద్భుతంగా శంకరాచార్యులు వారే రాశారు కనకదుర్గానంద లహరి అని. అది కూడా చెప్పేశారా? ఓహో, అది కూడా అయిపోయిందటమ్మ. ఉత్తర దేశంలో కనకదుర్గానంద లహరి బాగా చదువుతారు. ఇటు కనకదుర్గానంద లహరి అంటే ఈ ఆనంద లహరులు ఎంత అద్భుతం అమ్మ. ఒక్కసారి మనస్సులో ఇంకో భావన లేకుండా నేను అడిగిన దానికి నిజాయితీగా నిజమైన సమాధానం చెప్పండి. ఎవరి ఎవరి ఇళ్లల్లో శంకరాచార్యుల వారి చిత్రపటం ఉంది? శంకరాచార్యుల వారి బొమ్మ దేవుడి గదిలో ఎవరెవరి ఇళ్లల్లో ఉంది? దేవుడి గదిలో. రెండో క్వశ్చన్, చిత్రపటం చెప్పారు, దేవుడి గూట్లో ఎంతమందికి ఉంది? ఇప్పుడు ఎవరెవరు చేయలేపలేదో దయ ఉంచి అందరూ మీ ఇంట్లో శంకరాచార్యుల వారి చిత్రపటం పెట్టుకోండి దేవుడి గదిలో. ఎందుకు పెట్టుకోవాలి? శివానందలహరి చదివారమ్మ, శివ పంచాక్షరి స్తోత్రం వచ్చిన వాళ్ళు చేయలేపండి, మహిషాసురమర్దిని స్తోత్రం వచ్చిన వాళ్ళు చేయలేపండి, గణపతి పంచరత్నం వచ్చిన వాళ్ళు చేయలేపండి, సౌందర్యలహరి వచ్చిన వాళ్ళు చేయలేపండి. ఎక్కువ చేతులు లేచినాయి. శివానందలహరి వచ్చిన వాళ్ళు చేయలేపండి. ఇదంతా ఏ తేరగా వచ్చిందా మనకి? ఎవరిస్తే వచ్చిందమ్మా? ఆయనేనా? ఆయన స్తోత్రాలు కావాలి. దేవుడి గూట్లో గురువుగా ఆయన ఉండకూడదు. ఏమ్మా, ఖచ్చితంగా ఎవరి ఎవరి దేవుడి గూట్లో ఇవన్నీ చేస్తూ శంకరాచార్యులు వారిని పెట్టుకోలేదో వాళ్ళు కృతజ్ఞులు అవుతారమ్మా. గురువుని అర్చిస్తే తప్ప దేవతలు ఆశీర్వదించరు. గురువులు అనుగ్రహిస్తే తప్ప. లక్ష్మీ అమ్మవారు కనకధారాస్తవం చదివినప్పుడు వచ్చి ఆశీర్వదించిందా? ఆ కనకవర్షం కురిపించిందా? ఎప్పుడు కురిపించింది? ఆయన అడిగాడు, అమ్మా సంపద ఇయ్యి ఆవిడికి అని. వీళ్ళ పూర్వజన్మలో ఏ పుణ్యం లేదు, నేను ఇవ్వలేను. ఏం చెప్పింది లక్ష్మీ అమ్మవారు? వీళ్ళ పూర్వజన్మలో ఏ పుణ్యము లేదు కాబట్టి నేను ఇవాళ ఇవ్వాలని నువ్వు అడిగినా నా మనస్సులో ఉన్నా నేను ఇవ్వలేను. వెంటనే శంకరాచార్యులు వారు ఏం చెప్పారమ్మా? ఇగో నా పాత్ర కనిపిస్తోందా చూడమ్మా అన్నాడు లక్ష్మీ అమ్మవారితో. ఇందులో ఎండిపోయిన ఉసిరికాయ ఉందా లేదా? ఉంది. ఇప్పుడు ఈమె వేసిందా వేయలేదా? ఈ వేసినటువంటి పుణ్యముతో ఈమెకేమిస్తావో అది ఇవ్వు అంటే, శంకరాచార్యుల వారిని మీరు చిత్రపటం పెట్టి అంత నైవేద్యం పెడితే ఆయన లక్ష్మీ అమ్మవారిని శాసించగలరు. ఇప్పుడు పెట్టారు నాకు, ఏమిస్తావో ఇవ్వు వీళ్ళకి అని. అందుకని శంకరాచార్యుల వారు ఉండాలి. సరస్వతి అమ్మవారిని ఒక్కసారి అలా ఆయన చిత్రపటం పెడితే వచ్చి లోపల కూర్చోవాల్సిందే, మీకు అనుమానం లేదు. స్తోత్రాలన్నీ ఒక్కసారి ఈ వేదిక మీద ఉన్న వాళ్ళని అడగండి అమ్మా. శృంగేరి పీఠానికి వెళ్ళక ముందుకి, శృంగేరి పీఠంతో అనుబంధమైన తర్వాతకి.